ஸ்ரீமன் நாராயணியம் தசக்கம் முப்பத்தி மூணு அம்பரீஷ சரித்தம் அம்பரீஷனின் வரலாறு श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द वैवस्वताक्यमनुपुत्र न भागजात नाभाग नामक नरेन्द्र सुतोम्बरीष सप्ता नवावृतमही दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च सदैव त्वत्प्रीतये सकलमेव वितन्वतोस्य भक्त्यैव देवनचिरादभृताः प्रसादम् येनास्य याचन मृतेऽ्यभिरक्षणार्थम् चक्रम् भवान् प्रविततार सहस्रदारम् सद्वादशी व्रतमतो भवदर्चनार्थम् वर्षम् ददौ मधुवनेयमुनोपकण्ठे पत्न्या समम् सुमनसा महतीं वितन्वन् पूजाम् द्विजेषु विसृ जन् पशुषष्टिकोटिम् तत्रात पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुम् वृतश्च संृपेण परातिशीलो मन्दं जगामयमुनां नियमान् विदास्यन् राज्ञात पारणमुकूर्त समाप्तिकेदाद्वारैव पारणमकारि भवत्परे n nah. प्राप्तो मुनिस्तदत दिव्यदृशा विजानन् क्षिप्यन् कृदो धृतजटो वितथा न कृत्यां कृत्या च तामसि धरा भुवनम् दहन्ति अग्रे विवीक्ष्य नृपतिर्नपदा च कम्पे त्वद्भक्तवादमभिवीक्ष्य सुदर्शनं ते कृत्या नलं शलभयन् मुनिमन् वदावे दावन्न शेषभुवने पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कालचक्रमति लङ्गयतीत्यपास्तः सर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन् निलयमेत्यमुनिम् न प्रोचे भवानः मृषी ननु भक्तदासः ज्ञानम् तपश्च विनयान्वितमेव मान्य ह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादक राजापसृत्य भवदस्त्रमसावनौषेत् चक्रे गते मुनिरदाद भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेक स मामनाश्वान् सम्भोज्य साधु तृषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं च समां पवनेशपायाः श्रीहर्ये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द